श्री गणेशाय नम श्री सरस्वत्य नम सर्वे दो नम सर्वे ब्राह्मणेभ्यो नम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरु साक्षात्म ब्रह्म नमः निराकार में निरा साकारमीडे डे गुणागारतो निर्गुणाधारमि डे सदा सर्जनं पालनं नाशनं च निरीहपि लीला हितं यो विधत्ते जगद्व्यापकं सच्चिदानन्दरूपम् तमीषं वनाधारमीडे, निराकारमीडेथ साकारमीडे गुणागारतो निर्गुणाधारमिडे सदा योगिनस् तन्मनस्कास्तु कास्तुवन्त, कृपालेशतो यस्य तत्त्वं भजन्ति <coughs> सुकर्तुं न कर्तुं तथा कर्तुमन्यत् समर्थं बले संप्रतिहारमिदे निराकारमीदेथ साकारमिदे गुणागारतो निर्गुणाधार्मिदे वृथापीदमानन्दधामत्वमेति प्रभो केवलं तद् दयाभाजनाय अकामोक्तिनामार्चनेन प्रसन्नं नुनिसार संसार संसार मीडे निराकार मीडेथ साकारमि गुणागारतो निर्गुणाधारमि विकारो न यस्मिन् प्रकारो न यस्य विरागानुरागौ न कुतरापि यस्य तथापि हलीला विधाप्तावतारम् जगत्शिक्ष परी मीडे, निराकार मीडेथ साकार मीडे तो निर निर्गुणाधारमीडे या देवी सर्वूतेषु श्रद्धारूपेण संस्थि नमस् नमस्त नमस्त नमो श्रम ओम जय म